दण्डस्य वेदना। कश्चित् महाराजः आसीत्। तस्य एकः एव पुत्रः। सः राजकुमारः गुरुकुले अध्ययनं करोति स्म। गुरुकुले यदा राजकुमारस्य अध्ययनं समाप्तं तदा महाराजः तं राजभवनं प्रति नेतुं गुरुकुलं गतवान्। तत्र राजकुमारस्य समावर्तनसमारोहः समाप्तः। ततः राजकुमारः आचार्यस्य प्रणामं कृतवान्। आचार्यः उक्तवान्, वत्स, मम दण्डम् आनयतु इति। राजकुमारः गत्वा दण्डम् आनीतवान्। आचार्यस्य हस्ते दत्तवान् च। आचार्यः झटिति दण्डेन राजकुमारं द्विवारं ताडितवान्। राजकुमारस्य पृष्ठे ताडनचिह्नम् उद्भूतम्। तद्दृष्ट्वापि आचार्यः शान्तः सन् एव राजकुमारं, वत्स, भवतः मङ्गलं भवतु, अधुना पित्रा सह गच्छतु इति उक्तवान्। विनम्रः राजकुमारः किमपि अनुक्त्वा पितुः समीपं गतवान्। राजा आश्चर्येण आचार्यं पृष्टवान्, आचार्य, मम पुत्रः कम् अपराधं कृतवान्? भवान् किमर्थं तं ताडितवान् इति। आचार्यः शान्तस्वरेण उक्तवान्, महाराज, भवतः पुत्रस्य शिक्षणे एतावान् एव लोपः आसीत् यत् सः कदापि दण्डनपात्रं नाभवत्। अत्यन्तं विनयशीलः सद्गुणः सः कदापि स्वस्य दण्डनस्य अवसरमेव न दत्तवान्। इतः परं तु सः शासकः भविष्यति। तदा तेन कदाचित् अन्ये दण्डनीयाः अपि भविष्यन्ति। यः अन्यान् दण्डयति सः स्वयं दण्डवेदनाम् अनुभूतवान् भवेत्। तदा एव दण्डितस्य वेदनां सः अवगच्छति। अतः एव अधुना मया सह दण्डितः इति। आचार्यस्य वचनं श्रुत्वा महाराजः नितरां सन्तुष्टः अभवत्। सः सन्तोषेण पुत्रं राजभवनं नीतवान्।